कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् अञ्जनानन्दनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीगुरुभ्यो नमः। सुन्दरकाण्डं चैप्टर 55 अथ श्रीमद्वाल्मीकिरामायणे सुन्दरकाण्डे पञ्चपञ्चाशः सर्गः हनुमत्रासः सन्दीप्यमानां विध्वस्तां त्रस्तरक्षो गणां पुरीम् अवेक्ष्य हनुमान् लङ्कां चिन्तयामास वानरः तस्याभूत्सु महांस्त्रासः कुत्सा चात्मन्यजायत लङ्कां प्रदहता कर्म किं स्वित्कृतमिदं मया धन्यास्ते पुरुषश्रेष्ठा ये बुद्ध्या कोपमुत्थितं निरुन्धन्ति महात्मानो दीप्तमग्निं इवाम्भसा क्रुद्धः पापं नरः कुर्यात् क्रुद्धो हन्यात् गुरूनपि क्रुद्धः परुषया वाचा नरः साधून् धिक्षिपेत् वाच्या वाचं प्रकुपितो न विजानाति कर्हिचित् नाकार्यम् अस्ति क्रुद्धस्य नावाच्यं विद्यते क्वचित् यः समुत्पतितं क्रोधं क्षमयैव निरस्यति यथोरगस्त्वयं जीर्णां स वै पुरुष उच्यते धिगस्तु मां सुदुर्बुद्धिं निर्लज्जं पापकृत्तमम् अचिन्तयित्वा तां सीताम् अग्निधं स्वामिघातकम् यदि दग्धा त्वियं लङ्का नूनमार्यापि जानकी दग्धा तेन मया भर्तुर्हतं कार्यम् अजानता यदर्थमयमारम्भः तत्कार्यम् अवसादितं मया हि दहता लङ्का न सीता परिरक्षिता ईषत्कार्यमिदं कार्यं कृतमासीन संशयः तस्य क्रोधाभिभूतेन मया मूलक्षयः कृतः विनष्टा जानकी नूनं न ह्यदग्धः प्रदृश्यते लङ्कायां कश्चिदुद्देशः सर्वाः भस्मीकृता पुरी यदि तद्विहतं कार्यं मम प्रज्ञा विपर्ययात् इहैव प्राणसंन्यासो ममापि ह्यद्य रोचते किमग्नौ निपतां यद्य अहो स्वेद् बडबामुखे शरीरमाहो सत्त्वानां दद्मि सागरवासिनां कथं हि जीवता शक्यो मया द्रष्टुं हरीश्वरः तौ वा पुरुषशार्दूलौ कार्यसर्वस्वघातिना मया खलु तदेवेदं रोषदोषात् प्रदर्शितं प्रथितं त्रिषु लोकेषु कपित्वम् अनवस्थितम् धिगस्तु राजसंभावम् अनीशम् अनवस्थितम् ईश्वरेणापि यद्रागान् मया सीता न रक्षिता विनष्टायां तु सीतायां तावुभौ विनशिष्यतः
तयोर्विनाशे सुग्रीवः सबन्धोर्विनशिष्यति। एतदेव वचः श्रुत्वा भरतो भ्रातृवत्सलः धर्मात्मा सह शत्रुघ्नः कथं शक्ष्यति जीवितुम्। इक्ष्वाकुवंशे धर्मिष्ठे गते नाशमसंशयम्। भविष्यन्ति प्रजा सर्वा शोकसन्तापपीडिताः। तदहं भाग्यरहितो लुप्तधर्मार्थसङ्ग्रहः रोषदोषपरीतात्मा व्यक्तं लोकविनाशनः इति चिन्तयतस्तस्य निमित्तान्युपपेदिरे। पूर्वमप्युपलब्धानि साक्षात् पुनरचिन्तयत्। अथवा चारु सर्वाङ्गी रक्षिता स्वेन तेजसा न नशिष्यति कल्याणी नाग्निरग्नौ प्रवर्तते। न हि धर्मात्मनस्तस्य भार्याम् अमिततेजसः स्वचारित्राभिगुप्तां तां स्पृष्टुमर्हति पावकः। नूनं रामप्रभावेण वैदेह्या सुकृतेन च यन्मां दहनकर्मायं नादहद्धव्यवाहनः। त्रयाणां भरतादीनां भ्रातॄणां देवता च या रामस्य च मनःकान्ता सा कथं विनशिष्यति। यद्वा दहनकर्मायं सर्वत्र प्रभुरव्ययः न मे दहति लाङ्गूलं कथमार्यां प्रदक्ष्यति। पुनश्चाचिन्तयत्रत्र हनुमान् विस्मितस्तदा हिरण्यनाभस्य गिरेर्जलमध्ये प्रदर्शनम्। तपसा सत्यवाक्येन अनन्यत्वाच्य भर्तरी अपि सा निर्दहेदग्निं न तामग्निः प्रदक्ष्यति। स तथा चिन्तयंस्तत्र देव्या धर्मपरिग्रहम् शुश्राव हनुमान् वाक्यं चारणानां महात्मनाम्। अहो खलु कृतं कर्म दुष्करं हि हनूमता अग्निं विसृजता भीक्ष्णं भीमं राक्षससद्मणि। प्रपलायितरक्षश्री बालवृद्धसमाकुला जनकोलाहलाद्माता क्रन्दन्ती वाद्रिकन्दरे। दग्धेयं नगरी लङ्का साटप्राकारतोरणा जानकी न च दग्धेति विस्मयोद्भुत एव नः। सनिमित्तैश्च दृष्टार्थैः कारणैश्च महागुणैः ऋषिवाक्यैश्च हनुमान् अभवत् प्रीतमानसः। ततः कपिः प्राप्तमनोरथार्थः तामक्षतां राजसुतां विदित्वा प्रत्यक्षतस्तां पुनरेव दृष्ट्वा प्रतिप्रयाणाय मतिञ्चकार। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 55 सर्गः। ॐ